ஓம் நம சிவாய. தோஷங்களில் மிக கடுமையான தோஷம் என்றால் அது பித்ருதோஷம்தான். பித்ருதோஷம் ஏற்பட காரணம் நமது தாய் வழி மற்றும் தந்தை வழி வாழ்ந்து மறைந்து போன முன்னோர்கள் நமது பித்ருக்கள் ஆவர். பித்ருக்களின் ஆத்மா சாந்தி அடையாததால் ஏற்படும் தோஷமே பித்ருதோஷமாகும். ஒருவர் முற்பிறவியில் தாய் தந்தையை கவனிக்காமல் இருப்பது, உடன் பிறந்தவர்களை கொடுமைப்படுத்துவது, கருச்சிதைவு செய்தல் இவையெல்லாம் பித்ருதோஷம் ஏற்படுவதற்கான காரணங்கள் ஆகும். எனவே பித்ருதோஷ ஸ்தோத்திரம் வியாசகிருதம். இந்த ஸ்தோத்திரத்தை அமாவாசை நாட்களில் கேட்டு வர பித்ருக்களால் ஏற்படும் தோஷங்கள் நீங்கும், சகல சௌபாகியம் உண்டாகும். அனைவரும் நலமோடும் வளமோடும் வாழ்க. ஓம் நம சிவாயா. வியாசகிருதம் பித்ருஸ்தோத்ரம். ஜாபாலிருவாச்ச குருன் வத மகாபாக வேதவ்யாச ஜகத்குரோ குருணாம் தாரதம் யஞ்ச கஸ்மாத் கிம் ஃபலமுச்யதே. व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वशा पितुश्वशा जनन्या च श्वशा गुरुजना स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः संवृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचित् दृष्टो न तस्य कस्यचिद्गतिः। जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः। विरुधैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपाधिविफलं तत्र दग्धजित्युक्तबीजवत्। पितृर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नात्तु पितरं यस्तु कियत् पुण्यं च कारयेत्। शतत्पुण्यफलं कोटिगुणमाप्नोत्य संशयम्। शृणु वक्ष्ये पितुस्तोत्रं विष्णवे ब्रह्मणेदितम्। नाभिभग्नोद्भवो येन दुष्टावपितरं शतम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः। सदा पराधक्षमिने। सुखाय सुखदाय च। दुर्लभं मानुषमिदं येन लब्धं मया वपुः सम्भावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादियस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितम्। नानापकर्म कृत्वापि यस्तौदि पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्मान् यथार्हति। इति बृहद्धर्मपुराणे पितृमातृभक्तिर्नाम द्वितीयोऽध्यायान्तर्गतं व्यासप्रोक्तं पितृस्तोत्रं सम्पूर्णम्।